प्रथमस्तु महायोगी द्वितीयप्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्ठस्यात् सर्वमङ्गलम् सप्तमः पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवे दशमानन्ददायकः एकादशमहारुद्रो द्वादशः करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातम् दत्तात्रेयो हरः परः क्षयापस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पते घोरे सङ्ग्रामेषु जलान्तरे रण्ये, व्याघ्रचोरभयादिषु आवर्तनसहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेयः सदा रक्षित् यशः सत्यं न संशयः विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते अपुत्रो लभते पुत्रम् पुत्रं लभते धनम् अभार्यो लभते भार्याम् सुखादि लभते सुखम् मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत् इति श्रीमद् श्रीमद्दत्तात्रेयद्वादशनामस्तोत्रं सम्पूर्णम् प्रथमस्तु महायोगी द्वितीयप्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्ठस्यात् सर्वमङ्गलम् सप्तमः पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेश दशमानन्ददायकः एकादशमहारुद्रो द्वादशः करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातम् दत्तात्रेयो हरः परः क्षयापस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पते घोरे सङ्ग्रामेषु जलान्तरे रण्ये। व्याघ्रचोरभयादिषु आवर्तनसहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेयः सदा रक्षित् यशः सत्यं न संशयः विद्यार्थी लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रम् पुत्रं लभते धनम् अभार्यो लभते भार्याम् सुखार्दी लभते सुखम् मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत् इति श्रीमद् दत्तात्रेय स्तोत्रम् सम्पूर्णम्